अनंत शरणं व्रजामि। जन्महावाक्येक लक्ष्यं संविन्मात्र विशुद्धमेकमेव द्वितीयं तत्सर्वजीवाश्रय परं ब्रह्म भयपदे शरणं व्रजामि। महामहिमा हरे सदोपाधि शून्य गुणेन विलिप्तं परम्परात् गत कारण कारणं क्षरातीतमेव क्षरातीतमेक परं ब्रह्म महामहिमा हरे विकार विहीन प्रमाण गम्यं चिदानंद रूपं चिदानंदमिशं प्रशांत स्वभास जगत भासकं सत् परब्रह्म तत्सरणमामि महामहिमा हरे। श्रुति भ्रमति स्वरूपं यदि न नमापेति तदंकार गम्य कठिन देव काले परम ब्रह्म तत्सरणमामि महामहिमा हरे। महिम्ना स्वकीर्ण दश प्रतिष्ठा विशुद्धं नाचभाव दधानं अवागोचरं निर्मलं निर्विशेषं परं ब्रह्म तत्सरणमामि महा। प्रपञ्चातीतं शाश्वतं चादिमूलं अलेखं विभूतिचिन कल्याणगन्धं विमुक्तिप्रदं छेदकं बन्धनानं परं ब्रह्म तत्सरणमामि महामहिमा हरे। त्वमेव प्रभु मे गुरु ज्ञानमूर्ति गुरुणां गुरुस्त्वं प्रभुणं सत्ये ममात्मेश्वर स्वं च बहुता च माता परं शान्तये त्वां शरणमामि महामहिमा हरे। त्वमात्मा त्वं ज्योतिषां ज्योतिरेव त्वमेव सत्यस्य सत्यस्वरूपं त्वमेव गोप्ता सुपर्णकारणं परं भक्तये त्वां शरणमामि महामहिमा हरे। भावात् तव प्रसाद भक्तिरैकान्तिके गुरुतर भवतापन चिते में अंतरात्मा सपद हृदय निबद्धा ग्रंथ में स्मरन्तु शरण प्रगतस्मित कैवल्यानि महामहिमा हरे। कल्याणार्थं प्रशान्तै जगति निवसतं प्राणिनां कुसुमाय ज्ञानाय नामाय स्फुटकलश विशेषणाय भयाय शुद्धं सिद्धं विबोधात्मक मदमजरं वाङ्मातीतमेक नित्यं लेखं शरणं भज भासमान महिमा महामहिमा हरे। प्रभु हे महिमा महाप्रभु प्रभात बाबू तांकर पितामाता आत्मार सदगति लाभ महामहिमा रे। पितामाता आत्मार सदगति लाभ बड़ पुअर भल सब विवाह कार्य कर महिमा शुभ मांगल्य कार्य कर महामहिमा विशारद दीर्घायु यशस्वी कर प्रभु महिमा महिमा चाकरी हो महामहिमा प्रमोशन हो जाओ महामहिमा ग्रामर मंगल हो महामहिमा प्रभु महिमा ग्रामर मंगल हो महामहिमा समस्त भक्त मानकर हरिभर बुझाना कर महामहिमा महाप्रभु पाल भगवंत महामहिमा माँ मानकर सर्वमंगल हो महामहिमा समस्त दुख कष्ट निवारण करतु महामहिमा समस्त अन्न वस्त्र सुखी करातु महामहिमा बुद्धि विद्या दियंतु महामहिमा दीर्घायु करतु महामहिमा ग्रामर सर्वविध मंगल हो महामहिमा भक्त मानकर दुख कष्ट निवारण महामहिमा महाप्रभु पाल भगवंत महामहिमा परम ब्रह्म महिमा जो देवेभ्यातपति जो देवानां पुरोहित पूर्व जो देवेभ्यो जात नाम रुचा ब्रह्म महामहिमा आत्मदा वरदा जस्य विश्वोपासते प्रशिषं जस्य देवा जस्य छायामृतं जस्य मृत्युः तस्मै देवाय हविषा विधेम महामहिमा हरे। जस्य सूर्य चक्षु चंद्रमाश्च पूर्णर्णव अग्नि जस्य क्रियास्य तस्मै ज्येष्ठाय ब्रह्मणे नमः महामहिमा हरे। प्रजापति चरति गर्भे अंतर्धामं बहुधा विजयते तस्य जोनि परिपसन्धिरः तस्मिन् हतस्तु भुवनानि विश्वा महामहिमा तेन देवरुद्रा पृथिवी च दुरः तेन स्वस्मितमुद्रनाथः अन्तरिक्षरसुमान तस्मै देवाय हविषा महामहिमा। जस्य द्यौर्मे पृथिवी च मही तस्मात् भवन्तरिक्षं तस्यास्वैश्वरो विततमहित्वा तस्मै देवाय अभिषादिदं महामहिमा। प्रजापति चरति गर्भे अंतर्धामना बहुधा विदयते तस्य जोनि परिपसन्धिरः तस्मिन् हतस्तु भुवनानि विश्वा महामहिमा। संक्रान्तासि अवसतस्थभावे अभ्येतं मनसा रजमानि तत्रादिश्रोतो विभाति तस्मै देवाय हविषा विधम महामहिमा। अरे।